श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। हरि ओम। श्रीशते लक्ष्मीशपत्न्यावहोरात्रे पार्श्वे नक्षत्रानिरूपमश्विनौ व्यात्तम् कृष्णन्निखानहमुं मयिखान सर्वलोकं मयिखान। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः, गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। भूर्भुवस्वा सद्गुरु साईनाथ देवताभ्यो नमः। सकलोपचारार्थे गन्धाक्षतपुष्पैः सम्पूज्य अथ धूपः। वनस्पतिरसोद्भूतो गन्धाढ्यो गन्ध उत्तमः, आघ्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। धूपोऽग्रापयामि, दीपं दर्शयामि। चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत, श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत। सद्गुरु साईनाथ देवताभ्यो नमः। दीपं समर्पयामि। दीपानान्तरनैवेद्यार्थे उपहारनैवेद्यं निवेदयामि। चतुरस्रमण्डलं कृत्वा धेनुमुद्रां प्रदर्शयेत्। गायत्री मन्त्राणि पात्राणि प्रोक्षयेत्। नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा, ॐ अपानाय स्वाहा, ॐ व्यानाय स्वाहा, ॐ उदानाय स्वाहा, ॐ समानाय स्वाहा, ॐ ब्रह्मणे नमः। मध्ये पानीयं समर्पयामि। पुनर्नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा, ॐ अपानाय स्वाहा, ॐ व्यानाय स्वाहा, ॐ उदानाय स्वाहा, ॐ समानाय स्वाहा, ॐ ब्रह्मणे नमः। हस्तप्रक्षालनं समर्पयामि। मुखप्रक्षालनं समर्पयामि। करोद्वर्तनार्थे चन्दनं समर्पयामि। सद्गुरु साईनाथ देवताभ्यो नमः। प्रार्थनापूर्वक नमस्कारं करोमि तथा च आराधक्यदीपं दर्शयामि।